स्तराजम् ब्रह्मणाम् ब्रह्मणस्पदानः शृण्वन्नोदभिस्सेदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजनीवती देयामभित्रयवतो आलो दिवो बृहदः पर्वतादा सरस्वती जलागन्तु यज्ञम् हवम् देवी जुलुषाणाम् कृताची शग्मान्नो वाजवृषति नृणोतु गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परम् ब्रह्म तस्मै श्रीगुरवे नमः कृताहितम् वनिभिर्गुह्यमानङ्गमिदेवासो कृतमन्वविन्दन् इन्द्र एकगो सूर्य एकम् जजानवेनादेकग्रस्वदयानिष्टचक्षुः यो देवानाम् प्रथमम् पुरस्ताद्विश्वाधियो रुद्रो महर्षिः हिरण्यगर्भम् पश्यत जायमानगोऽसरो देवः शुभया स्मृत्या संयुनक्तु यस्मात् परन्न परमस्ति किञ्चिद्यस्मान्नानीयो न ध्यायोऽस्ति कश्चित् वृक्षैव स्तब्धो वितिष्ठत्येकस्ते वेदम् पूर्णम् पुरुषेण सर्वम् न प्रजया धनेन त्यागेनैके अमृतत्वमानसुः परेण नागन्निहितम् गुहायाम् विभ्राजते तद्वितयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगाद्यतयश्रद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ते सर्वे परम् परमेश्वरभूतम् यत्पुण्डरीकम् परमध्यदग्रस्थम् तथाविदरण्यगणम् विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादोस्वर प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः शङ्कररूपेण मच्चित्तम् भङ्गीकृतमभूद्यया किङ्करीयस्य सामाया शङ्कराचार्यमाश्रये प्रह्लादवरदो देवो यो नृसिंहः परो हरिः नृसिंहोपासकम् नित्यन्तम् नृसिंहगुरुम् भजे श्रीसच्चिदानन्द शिवाभिनव्य नृसिंह भारत्यभिधान यतीन्द्रान् विद्यानिधीन् मन्त्रनिधीन् सदात्मनिष्ठान् भजे मानव शम्भुरूपान् सदात्मध्याननिरतम् विषयेभ्यः पराङ्मुखम् मौलिशास्त्रेषु निष्णातम् चन्द्रशेखर भारतीम् विवेकिनम् महाप्रज्ञम् धैर्यौदार्यक्षमानिधिम् सदाभिनवपूर्णम् विद्यातीर्थगुरुम् भजे भारतीकरुणापात्रम् भारतीपदभूषणम् भारतीपदमारूढम् भारतीतीर्थमाश्रये विद्यालये सम्पन्नम् वेतरागम् विवेकिनम् वन्दे वेदान्ततत्त्वज्ञम् विधुशेखर भारती मैं చెప్తాను అందరూ చెప్పండి శ్రీమద్ పరమహంస పరివ్రాజకాచార్యవర్య శ్రీమద్ పరమహంస పరివ్రాజక ఆచార్యవర్య పదవాక్య ప్రమాణ పారావార పారీణ యమ నియమ ఆసన ప్రాణాయామ ప్రత్యాహార ధారణ ధ్యాన समाधि अष्टांग योगानुष्ठान निष्ठा तपश्चक्रवर्ती अनादि अविच्छिन्न गुरु परंपरा प्राप्त षड्दर्शन स्थापनाचार्य व्याख्यान सिंहासन अधीश्वर सकल निगम आगम अभिज्ञा सारहृदय स्वतंत्र महाराजधानी कर्नाटक सिंहासन प्रतिष्ठापन आचार्य
ఋష్యశృంగ పురవరాధీశ్వర తుంగభద్రా తీరవాసి శ్రీమద్ విద్యాశంకర పాదపద్మ ఆరాధక శ్రీమద్ జగద్గురు శ్రీమద్ అభినవ విద్యాతీర్థ మహాస్వామి గురు కరకమల సంజాత శ్రీమద్ జగద్గురు శ్రీ శ్రీ భారతీ తీర్థ మహాస్వామినాం తత్కరకమల సంజాత శ్రీమద్ జగద్గురు శ్రీ శ్రీ విధుశేఖర భారతీ మహాస్వామినాం చరణారవిందయోః సాష్టాంగ ప్రణామాన్ సమర్పయామః. ప్రోక్తో వేదాంతే ప్రతిష్ఠితః తత్సత్ప్రతిరస్య పరస్య మహేశ్వరః. ఓం నమః